जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत्समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 11 श्लोका नंबर 1। अथ एकादशः सर्गः। अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः। न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी। न भोक्तुं नाप्यलङ्कर्तुं न पानमुपसेवितुम्। नान्यं नरमुपस्थातुं सुराणामपि चेश्वरम्। न हि रामसमः कश्चित् विद्यते त्रिदशेष्वपि। अन्येयमिति निश्चित्य भूयस्तत्र चचारसः। पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः। क्रीडितेनापराह्लान्ता गीतेन च तथा पराः। नृत्येन चापराह्लान्ता पाणविप्रहतास्तथा। मुरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः। तथा स्तरणमुख्येषु संविष्टाश्चापरा स्त्रियः। अङ्गनानां सहस्रेण भूषितेन विभूषणैः। रूपसंलापशीलेन युक्तगीतार्थभाषिणा। देशकालाभियुक्तेन युक्तवाक्याभिधायिना। रताधिकेन संयुक्तां ददर्श हरियूथपः। अन्यत्रापि वरस्त्रीणां रूपसंलापशायिनां सहस्रं युवतीनां तु प्रसुप्तं स ददर्शः। देशकालाभियुक्तं तु युक्तावाक्याभिधायितत्। रताविरतसंसुप्तं ददर्श हरियूथपः। तासां मध्ये महाबाहुशुशुभे राक्षसेश्वरः। गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः। स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं। करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः। सर्वकामैरुपेतां च पाणभूमिं महात्मनः। ददर्श कपिशार्दूलस्तस्य रक्षः पतेर्गृहे। मृगाणां महिषाणां च वराहाणां च भागशः। तत्र न्यस्तानि मांसानि पाणभूमौ ददर्श सः। रौक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान् ददर्श कपिशार्दूलो। मयूरान् कुक्कुटांस्तथा वराहवाध्रीनसकान् दधि सौपर्चलायुतान्। शल्यान् मृगमयूरांश्च हनुमानन्ववैक्षत। कृकलान् विविधांश्चागान् छशकानर्धभक्षितान्। महिषानेकशल्यांश्च मेषांश्च कृतनिष्ठितान्। लेह्यानुच्चावचान् पेयान् भोज्यान्युच्चावचानि च। तथाम्ललवनोत्तंसैर्विविधैर्रागखाण्डवैः। महानूपुरकेयूरैरपविद्धैर्महाधनैः। पाणभाजनविक्षिप्तैः फलैश्च विविधैरपि। कृतपुष्पोपहाराभूरधिकं पुष्यति श्रियं। तत्र तत्र च विन्यस्तैः सुश्लिष्टशयनासनैः।
पाणभूमिर्विनावन्यं प्रदीप्तेवोपलक्ष्यते बहुप्रकारैर्विविधैर्वरसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः पाणभूमिगतैः पृथक् दिव्याः प्रसन्ना विविधाः सुराः कृतसुरा अपि शर्करासवमाध्वीकाः पुष्पासवफलासवाः वासचूर्णैश्च विविधैर्मृष्टास्तैस्तैः पृथक् पृथक् सन्तताशुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः हिरण्मयैश्च कलशैर्भाजनैस्फाटिकैरपि जाम्बूनदमयैश्चान्यैः करकैरभिसंवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठां तथा भूमिं कपिस्तत्र ददर्श सः सोपश्यच्छातकुम्भानि सीधोर्मणिमयानि च तानि तानि च पूर्णानि भाजनानि महाकपिः क्वचिदर्धावशेषाणि क्वचित् पीतान्यशेषतः क्वचिन्नैव प्रपीतानि पानानि स ददर्शः क्वचित् भक्ष्यांश्च विविधान् क्वचित् पानानि भागशः क्वचिदर्धावशेषाणि पश्यन् वै विचचारः शयनान्यत्र नारीणां शून्यानि बहुधा पुनः परस्परं समाश्लिष्य काश्चित् सुप्तावराङ्गनाः काचिच्च वस्त्रमन्यस्या अपहृत्योपगुह्य च उपगम्या बला सुप्ता निद्राबलपराजिता जानकीकान्तस्मरणं जय जय राम राम।